सर्वसिद्धिदायक विश्वमंगलं श्रीवामदेव कवचम्। ओं श्री गणेशाय नमः। ओं श्रीदेव्यै सदा सुफलदायिन्यै नमः। श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव वामदेवस्य पार्वती गुह्याति गुह्यं परमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशि ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं वामदेवस्य देवता इन्द्रो बीजं पराशक्तिः तारं कीलकमीरितं धर्मार्थकाममोक्षार्थ विनियोग इतीरितः। अस्य श्रीवामदेवकवचस्य भैरवऋषिः अनुष्टुप् छन्दः श्रीवामदेवो देवता इन्द्रो बीजं पराशक्तिः तारं कीलक्रीं धर्मार्थकाममोक्षार्थे कवचपाठे विनियोगः। भैरवऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीवामदेवदेवतायै नमः हृदि इन्द्रो बीजाय नमः गुह्ये पराशक्तये नमः पादयोः तारं कीलकाय नमः नाभौ कवचपाठे विनियोगः सर्वाङ्गे अथ ध्यानं वरक्षमालाभयढक्कहस्तः सरोजकिञ्जल्कसमानवर्णः त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीच्यां दिशि वामदेवः। ॐ वां शिरः पातु मे देवो ललाटं ह्रीं सदा मम वामदेवः प्रदेशं मे बीजद्वयस्वरूपिणं हुं पातु लोचनद्वन्द्वं मुखं हि बीजरूपिणं ह्रीङ्कारो कण्ठदेलं ह्रीं पातु स्कन्धयोर्मम वामदेवो सदा पातु भुजौ सव्येतरौ मम ह्रीङ्कारो हृदयं पातु ह्रीं सेव्यादुदरं मम ह्रीं नाभौ पातु सततं देवो ह्रीङ्काररूपकः अव्यान्मे लिङ्गदेशञ्च ह्रीं रक्षेद्गुददेशके चन्द्रबीजं पातु पादौ नमः पादतलं मम दशाक्षरः पातु नित्यं सर्वाङ्गं मम सर्वदा अन्तर्बहिश्च मां पातु वामदेवश्च भैरवः भगलिङ्गामृतप्रीतो सर्वसन्धिषु रक्षतु शङ्करो मां सदा पातु ममेन्द्रियसमानकं शिवो ममेन्द्रियार्थेषु रक्षयेदखिलेष्वपि वामदेवः पश्चिमेव्या दक्षिणे देवदत्तकः भगलिङ्गामृतप्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे सङ्घारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च घोररावाट्टाट्टहासो मे शिवो त्वं सुशोभितः पातु विघ्नेषु घोरेषु जगद्रुधिरभक्षकः करालवदनो घोरः प्रेतकोलाहलप्रियः मुक्तकेशः सुकेशश्च मदिरोन्मत्तभैरवः देवदत्तो महोग्रश्च सदा श्मशानगः परः शिरसः पादपर्यन्तं देवदत्तोऽवतास्तदा इतीदं कवचं दिव्यं साधकानां सुदुर्लभं मन्त्रसिद्धिकरं साक्षान् महादेवस्य भासितम् इदं कवचमज्ञात्वा योजयेद्वामदेवकः शतलक्षप्रजप्तोऽपि तस्य देवो न सिद्ध्यते न शस्त्रघातमाप्नोति सोचिरन्मृत्युमापुनुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं परं त्रिसन्ध्यं पठनादस्य
कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरणतुल्योऽसौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यस्तस्य वश्यं जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वमङ्गलं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यञ्च गोपनीयं स्वयोनिवत् श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव वामदेवस्य पार्वती गुह्यातिगुह्यं परमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशि ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं वामदेवश्च देवता इन्द्रो बीजं पराशक्तिः तारं कीलकमीरितं धर्मार्थकाममोक्षार्थ विनियोग इतीरितः अस्य श्रीवामदेवकवचस्य भैरवऋषिः अनुष्टुप् छन्दः श्रीवामदेवो देवता इन्द्रो बीजं पराशक्तिः तारं कीलक्रीं धर्मार्थकाममोक्षार्थे कवचपाठे विनियोगः भैरवऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीवामदेवदेवतायै नमः हृदि इन्द्रो बीजाय नमः गुह्ये पराशक्तये नमः पादयोः तारं कीलकाय नमः नाभौ कवचपाठे विनियोगः सर्वाङ्गे अथ ध्यानं वरक्षमालाभयढक्कहस्तः सरोजकिञ्जल्कसमानवर्णः त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीच्यां दिशि वामदेवः ॐ वां शिरः पातु मे देवो ललाटं ह्रीं सदा मम वामदेवः प्रदेशं मे बीजद्वयस्वरूपिणं हुं पातु लोचनद्वन्द्वं मुखं हि बीजरूपिणं ह्रीङ्कारो कण्ठदेलं ह्रीं पातु स्कन्धयोर्मम वामदेवो सदा पातु भुजौ सव्येतरौ मम ह्रीङ्कारो हृदयं पातु ह्रीं सेव्यादुदरं मम ह्रीं नाभौ पातु सततं देवो ह्रीङ्काररूपकः अव्यान्मे लिङ्गदेशञ्च ह्रीं रक्षेद्गुददेशके चन्द्रबीजं पातु पादौ नमः पादतलं मम दशाक्षरः पातु नित्यं सर्वाङ्गं मम सर्वदा अन्तर्बहिश्च मां पातु वामदेवश्च भैरवः भगलिङ्गामृतप्रीतो सर्वसन्धिषु रक्षतु शङ्करो मां सदा पातु ममेन्द्रियसमानकं शिवो ममेन्द्रियार्थेषु रक्षयेदखिलेष्वपि वामदेवः पश्चिमेव्या दक्षिणे देवदत्तकः भगलिङ्गामृतप्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे सङ्घारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च घोररावाट्टाट्टहासो मे शिवो त्वं सुशोभितः पातु विघ्नेषु घोरेषु जगद्रुधिरभक्षकः करालवदनो घोरः प्रेतकोलाहलप्रियः मुक्तकेशः सुकेशश्च मदिरोन्मत्तभैरवः देवदत्तो महोग्रश्च सदा श्मशानगः परः शिरसः पादपर्यन्तं
देवदत्तोऽवतास्तदा इतीदं कवचं दिव्यं साधकानां सुदुर्लभं मन्त्रसिद्धिकरं साक्षान् महादेवस्य भासितम् इदं कवचमज्ञात्वा योजयेद्वामदेवकः शतलक्षप्रजप्तोऽपि तस्य देवो न सिद्ध्यते न शस्त्रघातमाप्नोति सोचिरन्मृत्युमापुनुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं परं त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरणतुल्योऽसौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यस्तस्य वश्यं जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वमङ्गलं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यञ्च गोपनीयं स्वयोनिवत् श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव वामदेवस्य पार्वती गुह्यातिगुह्यं परमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशि ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं वामदेवश्च देवता इन्द्रो बीजं पराशक्तिः तारं कीलकमीरितं धर्मार्थकाममोक्षार्थ विनियोग इतीरितः अस्य श्रीवामदेवकवचस्य भैरवऋषिः अनुष्टुप् छन्दः श्रीवामदेवो देवता इन्द्रो बीजं पराशक्तिः तारं कीलक्रीं धर्मार्थकाममोक्षार्थे कवचपाठे विनियोगः भैरवऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीवामदेवदेवतायै नमः हृदि इन्द्रो बीजाय नमः गुह्ये पराशक्तये नमः पादयोः तारं कीलकाय नमः नाभौ कवचपाठे विनियोगः सर्वाङ्गे अथ ध्यानं वरक्षमालाभयढक्कहस्तः सरोजकिञ्जल्कसमानवर्णः त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीच्यां दिशि वामदेवः ॐ वां शिरः पातु मे देवो ललाटं ह्रीं सदा मम वामदेवः प्रदेशं मे बीजद्वयस्वरूपिणं हुं पातु लोचनद्वन्द्वं मुखं हि बीजरूपिणं ह्रीङ्कारो कण्ठदेलं ह्रीं पातु स्कन्धयोर्मम वामदेवो सदा पातु भुजौ सव्येतरौ मम ह्रीङ्कारो हृदयं पातु ह्रीं सेव्यादुदरं मम ह्रीं नाभौ पातु सततं देवो ह्रीङ्काररूपकः अव्यान्मे लिङ्गदेशञ्च ह्रीं रक्षेद्गुददेशके चन्द्रबीजं पातु पादौ नमः पादतलं मम दशाक्षरः पातु नित्यं सर्वाङ्गं मम सर्वदा अन्तर्बहिश्च मां पातु वामदेवश्च भैरवः भगलिङ्गामृतप्रीतो सर्वसन्धिषु रक्षतु शङ्करो मां सदा पातु ममेन्द्रियसमानकं शिवो ममेन्द्रियार्थेषु रक्षयेदखिलेष्वपि वामदेवः पश्चिमेव्या दक्षिणे देवदत्तकः भगलिङ्गामृतप्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु
पूर्वे संहारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च घोररावाट्टाट्टहासो मे शिवो त्वं सुशोभितः पातु विघ्नेषु घोरेषु जगद्रुधिरभक्षकः करालवदनो घोरः प्रेतकोलाहलप्रियः मुक्तकेशः सुकेशश्च मदिरोन्मत्तभैरवः देवदत्तो महोग्रश्च सदा श्मशानगः परः शिरसः पादपर्यन्तं देवदत्तोऽवतास्तदा इतीदं कवचं दिव्यं साधकानां सुदुर्लभं मन्त्रसिद्धिकरं साक्षान् महादेवस्य भासितम् इदं कवचमज्ञात्वा योजयेद्वामदेवकः शतलक्षप्रजप्तोऽपि तस्य देवो न सिद्ध्यते न शस्त्रघातमाप्नोति सोचिरन्मृत्युमापुनुयात् मन्त्रेण म्रियते योगे रक्षयेत् कवचं परं त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरणतुल्योऽसौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यस्तस्यवश्यं जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वमङ्गलं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यञ्च गोपनीयं स्वयोनिवत् श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव वामदेवस्य पार्वती गुह्यातिगुह्यं परमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशि ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं वामदेवश्च देवता इन्द्रो बीजं पराशक्तिः तारं कीलकमीरितं धर्मार्थकाममोक्षार्थ विनियोग इतीरितः अस्य श्रीवामदेवकवचस्य भैरवऋषिः अनुष्टुप् छन्दः श्रीवामदेवो देवता इन्द्रो बीजं पराशक्तिः तारं कीलक्रीं धर्मार्थकाममोक्षार्थे कवचपाठे विनियोगः भैरवऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीवामदेवदेवतायै नमः हृदि इन्द्रो बीजाय नमः गुह्ये पराशक्तये नमः पादयोः तारं कीलकाय नमः नाभौ कवचपाठे विनियोगः सर्वाङ्गे अथ ध्यानं वरक्षमालाभयढक्कहस्तः सरोजकिञ्जल्कसमानवर्णः त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीच्यां दिशि वामदेवः ॐ वां शिरः पातु मे देवो ललाटं ह्रीं सदा मम वामदेवः प्रदेशं मे बीजद्वयस्वरूपिणं हुं पातु लोचनद्वन्द्वं मुखं हि बीजरूपिणं ह्रीङ्कारो कण्ठदेलं ह्रीं पातु स्कन्धयोर्मम वामदेवो सदा पातु भुजौ सव्येतरौ मम ह्रीङ्कारो हृदयं पातु ह्रीं सेव्यादुदरं मम ह्रीं नाभौ पातु सततं देवो ह्रीङ्काररूपकः अव्यान्मे लिङ्गदेशञ्च ह्रीं रक्षेद्गुददेशके चन्द्रबीजं पातु पादौ नमः पादतलं मम दशाक्षरः पातु नित्यं
सर्वाङ्गं मम सर्वदा अन्तर्बहिश्च मां पातु वामदेवश्च भैरवः भगलिङ्गामृतप्रीतो सर्वसन्धिषु रक्षतु शङ्करो मां सदा पातु ममेन्द्रियसमानकं शिवो ममेन्द्रियार्थेषु रक्षयेदखिलेष्वपि वामदेवः पश्चिमेव्या दक्षिणे देवदत्तकः भगलिङ्गामृतप्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च घोररावाट्टाट्टहासो मे शिवो त्वं सुशोभितः पातु विघ्नेषु घोरेषु जगद्रुधिरभक्षकः करालवदनो घोरः प्रेतकोलाहलप्रियः मुक्तकेशः सुकेशश्च मदिरोन्मत्तभैरवः देवदत्तो महोग्रश्च सदा श्मशानगः परः शिरसः पादपर्यन्तं देवदत्तोऽवतास्तदा इतीदं कवचं दिव्यं साधकानां सुदुर्लभं मन्त्रसिद्धिकरं साक्षान् महादेवस्य भासितम् इदं कवचमज्ञात्वा योजयेद्वामदेवकः शतलक्षप्रजप्तोऽपि तस्य देवो न सिद्ध्यते न शस्त्रघातमाप्नोति सोचिरन्मृत्युमापुनुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं परं त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरणतुल्योऽसौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यस्तस्यवश्यं जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वमङ्गलं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यञ्च गोपनीयं स्वयोनिवत् श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपञ्च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव वामदेवस्य पार्वती गुह्यातिगुह्यं परमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशि ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं वामदेवश्च देवता इन्द्रो बीजं पराशक्तिः तारं कीलकमीरितं धर्मार्थकाममोक्षार्थ विनियोग इतीरितः अस्य श्रीवामदेवकवचस्य भैरवऋषिः अनुष्टुप् छन्दः श्रीवामदेवो देवता इन्द्रो बीजं पराशक्तिः तारं कीलक्रीं धर्मार्थकाममोक्षार्थे कवचपाठे विनियोगः भैरवऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीवामदेवदेवतायै नमः हृदि इन्द्रो बीजाय नमः गुह्ये पराशक्तये नमः पादयोः तारं कीलकाय नमः नाभौ कवचपाठे विनियोगः सर्वाङ्गे अथ ध्यानं वरक्षमालाभयढक्कहस्तः सरोजकिञ्जल्कसमानवर्णः त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीच्यां दिशि वामदेवः ॐ वां शिरः पातु मे देवो ललाटं ह्रीं सदा मम वामदेवः प्रदेशं मे बीजद्वयस्वरूपिणं हुं पातु लोचनद्वन्द्वं मुखं हि बीजरूपिणं
ह्रीङ्कारो कण्ठदेलं ह्रीं पातु स्कन्धयोर्मम। वामदेवो सदा पातु भुजौ सव्येतरौ मम। ह्रीङ्कारो हृदयं पातु ह्रीं सेव्यादुदरं मम। ह्रीं नाभौ पातु सततं देवो ह्रीङ्काररूपकः। अव्यान्मे लिङ्गदेशञ्च ह्रीं रक्षेद्गुददेशके। चन्द्रबीजं पातु पादौ नमः पादतलं मम। दशाक्षरः पातु नित्यं सर्वाङ्गं मम सर्वदा। अन्तर्बहिश्च मां पातु वामदेवश्च भैरवः। भगलिङ्गामृतप्रीतो सर्वसन्धिषु रक्षतु। शङ्करो मां सदा पातु ममेन्द्रियसमानकं। शिवो ममेन्द्रियार्थेषु रक्षयेदखिलेष्वपि। वामदेवः पश्चिमेव्या दक्षिणे देवदत्तकः। भगलिङ्गामृतप्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः। दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च। घोररावाट्टाट्टहासो मे शिवो त्वं सुशोभितः। पातु विघ्नेषु घोरेषु जगद्रुधिरभक्षकः। करालवदनो घोरः प्रेतकोलाहलप्रियः। मुक्तकेशः सुकेशश्च मदिरोन्मत्तभैरवः। देवदत्तो महोग्रश्च सदा श्मशानगः परः। शिरसः पादपर्यन्तं देवदत्तोऽवतास्तदा। इतीदं कवचं दिव्यं साधकानां सुदुर्लभं। मन्त्रसिद्धिकरं साक्षान् महादेवस्य भासितम्। इदं कवचमज्ञात्वा योजयेद्वामदेवकः। शतलक्षप्रजप्तोऽपि तस्य देवो न सिध्यते। न शस्त्रघातमाप्नोति सोचिरन्मृत्युमापुनुयात्। मन्त्रेण म्रियते योगी रक्षयेत् कवचं परम्। त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती। सिद्धयोष्टौ करे तस्य महेश इव चापरः। रूपेण स्मरणतुल्योऽसौ कामिनीनां प्रियो भवेत्। तस्मादेतत्सु कवचं न देयं यस्य कस्यचित्। भक्तियुक्ताय शान्ताय दानशीलाय धीमते। यो ददाति सुशिष्येभ्यस्तस्य वश्यं जगद्भवेत्। गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं। यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः। श्रीविश्वमङ्गलं नाम कवचं न प्रकाशयेत्। रहस्यातिरहस्यञ्च गोपनीयं स्वयोनिवत्। श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं। मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं। सर्वसम्पत्प्रदं चैव वामदेवस्य पार्वती। गुह्यातिगुह्यं परमं मूलविद्यामयं ध्रुवं। परमार्थप्रदं नित्यं भोगमोक्षैककारणं। महाभयहरं देवी महैश्वर्यप्रदं शिवे। कवचस्यास्य देवेशि ऋषिर्भैरव ईरितः। अनुष्टुप् छन्द इत्युक्तं वामदेवश्च देवता। इन्द्रो बीजं पराशक्तिः तारं कीलकमीरितं। धर्मार्थकाममोक्षार्थ विनियोग इतीरितः। अस्य श्रीवामदेवकवचस्य भैरवऋषिः अनुष्टुप् छन्दः। श्रीवामदेवो देवता इन्द्रो बीजं पराशक्तिः तारं कीलक्रीं। धर्मार्थकाममोक्षार्थे कवचपाठे विनियोगः। भैरवऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे। श्रीवामदेवदेवतायै नमः हृदि। इन्द्रो बीजाय नमः गुह्ये। पराशक्तये नमः पादयोः। तारं कीलकाय नमः नाभौ।
कवचपाठे विनियोगः सर्वाङ्गे अथ ध्यानम्। वरक्षमालाभयढक्कहस्तः सरोजकिञ्जल्कसमानवर्णः त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीच्यां दिशि वामदेवः। ॐ वां शिरः पातु मे देवो ललाटं ह्रीं सदा मम। वामदेवः प्रदेशं मे बीजद्वयस्वरूपिणं हुं पातु लोचनद्वन्द्वं मुखं हि बीजरूपिणं। ह्रीङ्कारो कण्ठदेलं ह्रीं पातु स्कन्धयोर्मम। वामदेवो सदा पातु भुजौ सव्येतरौ मम। ह्रीङ्कारो हृदयं पातु ह्रीं सेव्यादुदरं मम। ह्रीं नाभौ पातु सततं देवो ह्रीङ्काररूपकः। अव्यान्मे लिङ्गदेशञ्च ह्रीं रक्षेद्गुददेशके। चन्द्रबीजं पातु पादौ नमः पादतलं मम। दशाक्षरः पातु नित्यं सर्वाङ्गं मम सर्वदा। अन्तर्बहिश्च मां पातु वामदेवश्च भैरवः। भगलिङ्गामृतप्रीतो सर्वसन्धिषु रक्षतु। शङ्करो मां सदा पातु ममेन्द्रियसमानकं। शिवो ममेन्द्रियार्थेषु रक्षयेदखिलेष्वपि। वामदेवः पश्चिमेव्या दक्षिणे देवदत्तकः। भगलिङ्गामृतप्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे सङ्घारभैरवः। दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च। घोररावाट्टाट्टहासो मे शिवो त्वं सुशोभितः। पातु विघ्नेषु घोरेषु जगद्रुधिरभक्षकः। करालवदनो घोरः प्रेतकोलाहलप्रियः। मुक्तकेशः सुकेशश्च मदिरोन्मत्तभैरवः। देवदत्तो महोग्रश्च सदा श्मशानगः परः। शिरसः पादपर्यन्तं देवदत्तोऽवतास्तदा। इतीदं कवचं दिव्यं साधकानां सुदुर्लभं। मन्त्रसिद्धिकरं साक्षान् महादेवस्य भासितम्। इदं कवचमज्ञात्वा योजयेद्वामदेवकः। शतलक्षप्रजप्तोऽपि तस्य देवो न सिद्ध्यते। न शस्त्रघातमाप्नोति सोचिरन्मृत्युमापुनुयात्। मन्त्रेण म्रियते योगी रक्षयेत् कवचं परम्। त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती। सिद्धयोष्टौ करे तस्य महेश इव चापरः। रूपेण स्मरणतुल्योऽसौ कामिनीनां प्रियो भवेत्। तस्मादेतत्सु कवचं न देयं यस्य कस्यचित्। भक्तियुक्ताय शान्ताय दानशीलाय धीमते। यो ददाति सुशिष्येभ्यस्तस्य वश्यं जगद्भवेत्। गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं। यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः। श्रीविश्वमङ्गलं नाम कवचं न प्रकाशयेत्। रहस्यातिरहस्यञ्च गोपनीयं स्वयोनिवत्। श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं। मूलमन्त्रस्वरूपञ्च विश्वमङ्गलकाभिधं। सर्वसम्पत्प्रदं चैव वामदेवस्य पार्वती। गुह्यातिगुह्यं परमं मूलविद्यामयं ध्रुवं। परमार्थप्रदं नित्यं भोगमोक्षैककारणं। महाभयहरं देवी महैश्वर्यप्रदं शिवे। कवचस्यास्य देवेशि ऋषिर्भैरव ईरितः। अनुष्टुप् छन्द इत्युक्तं वामदेवश्च देवता। इन्द्रो बीजं पराशक्तिः तारं कीलकमीरितं। धर्मार्थकाममोक्षार्थ विनियोग इतीरितः।
अस्य श्रीवामदेवकवचस्य भैरवऋषिः अनुष्टुप् छन्दः। श्रीवामदेवो देवता इन्द्रो बीजं पराशक्तिः तारं कीलक्रीं धर्मार्थकाममोक्षार्थे कवचपाठे विनियोगः। भैरवऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे। श्रीवामदेवदेवतायै नमः हृदि इन्द्रो बीजाय नमः गुह्ये। पराशक्तये नमः पादयोः तारं कीलकाय नमः नाभौ। कवचपाठे विनियोगः सर्वाङ्गे अथ ध्यानम्। वरक्षमालाभयढक्कहस्तः सरोजकिञ्जल्कसमानवर्णः त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीच्यां दिशि वामदेवः। ॐ वां शिरः पातु मे देवो ललाटं ह्रीं सदा मम। वामदेवः प्रदेशं मे बीजद्वयस्वरूपिणं। हुं पातु लोचनद्वन्द्वं मुखं हि बीजरूपिणं। ह्रीङ्कारो कण्ठदेलं ह्रीं पातु स्कन्धयोर्मम। वामदेवो सदा पातु भुजौ सव्येतरौ मम। ह्रीङ्कारो हृदयं पातु ह्रीं सेव्यादुदरं मम। ह्रीं नाभौ पातु सततं देवो ह्रीङ्काररूपकः। अव्यान्मे लिङ्गदेशञ्च ह्रीं रक्षेद्गुददेशके। चन्द्रबीजं पातु पादौ नमः पादतलं मम। दशाक्षरः पातु नित्यं सर्वाङ्गं मम सर्वदा। अन्तर्बहिश्च मां पातु वामदेवश्च भैरवः। भगलिङ्गामृतप्रीतो सर्वसन्धिषु रक्षतु। शङ्करो मां सदा पातु ममेन्द्रियसमानकम्। शिवो ममेन्द्रियार्थेषु रक्षयेदखिलेष्वपि। वामदेवः पश्चिमेव्या दक्षिणे देवदत्तकः। भगलिङ्गामृतप्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः। दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च। घोररावाट्टाट्टहासो मे शिवो त्वं सुशोभितः। पातु विघ्नेषु घोरेषु जगद्रुधिरभक्षकः। करालवदनो घोरः प्रेतकोलाहलप्रियः। मुक्तकेशः सुकेशश्च मदिरोन्मत्तभैरवः। देवदत्तो महोग्रश्च सदा श्मशानगः परः। शिरसः पादपर्यन्तं देवदत्तोऽवतास्तदा। इतीदं कवचं दिव्यं साधकानां सुदुर्लभं। मन्त्रसिद्धिकरं साक्षान् महादेवस्य भासितम्। इदं कवचमज्ञात्वा योजयेद्वामदेवकः। शतलक्षप्रजप्तोऽपि तस्य देवो न सिध्यते। न शस्त्रघातमाप्नोति सोचिरन्मृत्युमापुनुयात्। मन्त्रेण म्रियते योगी रक्षयेत् कवचं परं। त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती। सिद्धयोष्टौ करे तस्य महेश इव चापरः। रूपेण स्मरणतुल्योऽसौ कामिनीनां प्रियो भवेत्। तस्मादेतत्सु कवचं न देयं यस्य कस्यचित्। भक्तियुक्ताय शान्ताय दानशीलाय धीमते। यो ददाति सुशिष्येभ्यस्तस्य वश्यं जगद्भवेत्। गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं। यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः। श्रीविश्वमङ्गलं नाम कवचं न प्रकाशयेत्। रहस्यातिरहस्यञ्च गोपनीयं स्वयोनिवत्। श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं। मूलमन्त्रस्वरूपञ्च विश्वमङ्गलकाभिधं। सर्वसम्पत्प्रदं चैव वामदेवस्य पार्वती। गुह्याति गुह्यं परमं
मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशि ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं वामदेवस्य देवता इन्द्रो बीजं पराशक्तिः तारं कीलकमीरितं धर्मार्थकाममोक्षार्थ विनियोग इतीरितः अस्य श्रीवामदेवकवचस्य भैरवऋषिः अनुष्टुप् छन्दः श्रीवामदेवो देवता इन्द्रो बीजं पराशक्तिः तारं कीलक्रीं धर्मार्थकाममोक्षार्थे कवचपाठे विनियोगः भैरवऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीवामदेवदेवतायै नमः हृदि इन्द्रो बीजाय नमः गुह्ये पराशक्तये नमः पादयोः तारं कीलकाय नमः नाभौ कवचपाठे विनियोगः सर्वाङ्गे अथ ध्यानं वरक्षमालाभयढक्कहस्तः सरोजकिञ्जल्कसमानवर्णः त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीच्यां दिशि वामदेवः ॐ वां शिरः पातु मे देवो ललाटं ह्रीं सदा मम वामदेवः प्रदेशं मे बीजद्वयस्वरूपिणं हुं पातु लोचनद्वन्द्वं मुखं हि बीजरूपिणं ह्रीङ्कारो कण्ठदेलं ह्रीं पातु स्कन्धयोर्मम वामदेवो सदा पातु भुजौ सव्येतरौ मम ह्रीङ्कारो हृदयं पातु ह्रीं सेव्यादुदरं मम ह्रीं नाभौ पातु सततं देवो ह्रीङ्काररूपकः अव्यान्मे लिङ्गदेशञ्च ह्रीं रक्षेद्गुददेशके चन्द्रबीजं पातु पादौ नमः पादतलं मम दशाक्षरः पातु नित्यं सर्वाङ्गं मम सर्वदा अन्तर्बहिश्च मां पातु वामदेवश्च भैरवः भगलिङ्गामृतप्रीतो सर्वसन्धिषु रक्षतु शङ्करो मां सदा पातु ममेन्द्रियसमानकं शिवो ममेन्द्रियार्थेषु रक्षयेदखिलेष्वपि वामदेवः पश्चिमेव्या दक्षिणे देवदत्तकः भगलिङ्गामृतप्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे सङ्घारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च घोररावाट्टाट्टहासो मे शिवो त्वं सुशोभितः पातु विघ्नेषु घोरेषु जगद्रुधिरभक्षकः करालवदनो घोरः प्रेतकोलाहलप्रियः मुक्तकेशः सुकेशश्च मदिरोन्मत्तभैरवः देवदत्तो महोग्रश्च सदा श्मशानगः परः शिरसः पादपर्यन्तं देवदत्तोऽवतास्तदा इतीदं कवचं दिव्यं साधकानां सुदुर्लभं मन्त्रसिद्धिकरं साक्षान् महादेवस्य भासितम् इदं कवचमज्ञात्वा योजयेद्वामदेवकः शतलक्षप्रजप्तोऽपि तस्य देवो न सिद्ध्यते न शस्त्रघातमाप्नोति सोचिरन्मृत्युमापुनुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं परं त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरणतुल्योऽसौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यस्तस्य वश्यं जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं यस्य कण्ठगतं तस्य
करस्थाः सर्वसिद्धयः। श्रीविश्वमङ्गलं नाम कवचं न प्रकाशयेत्, रहस्यातिरहस्यञ्च गोपनीयं स्वयोनिवत्। श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं, मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं। सर्वसम्पत्प्रदं चैव वामदेवस्य पार्वती, गुह्यातिगुह्यं परमं मूलविद्यामयं ध्रुवं। परमार्थप्रदं नित्यं भोगमोक्षैककारणं, महाभयहरं देवी महैश्वर्यप्रदं शिवे। कवचस्यास्य देवेशि ऋषिर्भैरव ईरितः, अनुष्टुप् छन्द इत्युक्तं वामदेवस्य देवता। इन्द्रो बीजं पराशक्तिः तारं कीलकमीरितं, धर्मार्थकाममोक्षार्थ विनियोग इतीरितः। अस्य श्रीवामदेवकवचस्य भैरवऋषिः अनुष्टुप् छन्दः। श्रीवामदेवो देवता, इन्द्रो बीजं पराशक्तिः तारं कीलक्रीं। धर्मार्थकाममोक्षार्थे कवचपाठे विनियोगः। भैरवऋषये नमः शिरसि, अनुष्टुप् छन्दसे नमः मुखे। श्रीवामदेवदेवतायै नमः हृदि, इन्द्रो बीजाय नमः गुह्ये। पराशक्तये नमः पादयोः, तारं कीलकाय नमः नाभौ। कवचपाठे विनियोगः सर्वाङ्गे। अथ ध्यानम्। वरक्षमालाभयढक्कहस्तः, सरोजकिञ्जल्कसमानवर्णः। त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीच्यां दिशि वामदेवः। ॐ वां शिरः पातु मे देवो, ललाटं ह्रीं सदा मम। वामदेवः प्रदेशं मे बीजद्वयस्वरूपिणं, हुं पातु लोचनद्वन्द्वं मुखं हि बीजरूपिणं। ह्रीङ्कारो कण्ठदेलं ह्रीं पातु स्कन्धयोर्मम। वामदेवो सदा पातु भुजौ सव्येतरौ मम। ह्रीङ्कारो हृदयं पातु, ह्रीं सेव्यादुदरं मम। ह्रीं नाभौ पातु सततं देवो ह्रीङ्काररूपकः। अव्यान्मे लिङ्गदेशञ्च ह्रीं रक्षेद्गुददेशके। चन्द्रबीजं पातु पादौ, नमः पादतलं मम। दशाक्षरः पातु नित्यं सर्वाङ्गं मम सर्वदा। अन्तर्बहिश्च मां पातु वामदेवश्च भैरवः। भगलिङ्गामृतप्रीतो सर्वसन्धिषु रक्षतु, शङ्करो मां सदा पातु ममेन्द्रियसमानकं। शिवो ममेन्द्रियार्थेषु रक्षयेदखिलेष्वपि। वामदेवः पश्चिमेव्या दक्षिणे देवदत्तकः। भगलिङ्गामृतप्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वे संहारभैरवः। दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च। घोररावाट्टाट्टहासो मे शिवो त्वं सुशोभितः। पातु विघ्नेषु घोरेषु जगद्रुधिरभक्षकः। करालवदनो घोरः प्रेतकोलाहलप्रियः। मुक्तकेशः सुकेशश्च मदिरोन्मत्तभैरवः। देवदत्तो महोग्रश्च सदा श्मशानगः परः। शिरसः पादपर्यन्तं देवदत्तोऽवतास्तदा। इतीदं कवचं दिव्यं साधकानां सुदुर्लभं। मन्त्रसिद्धिकरं साक्षान् महादेवस्य भासितम्। इदं कवचमज्ञात्वा योजयेद्वामदेवकः। शतलक्षप्रजप्तोऽपि तस्य देवो न सिद्ध्यते। न शस्त्रघातमाप्नोति सोचिरन्मृत्युमापुनुयात्। मन्त्रेण म्रियते योगी रक्षयेत् कवचं परम्। त्रिसन्ध्यं पठनादस्य
कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरणतुल्योऽसौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यस्तस्य वश्यं जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वमङ्गलं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यञ्च गोपनीयं स्वयोनिवत् श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव वामदेवस्य पार्वती गुह्यातिगुह्यं परमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशि ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं वामदेवश्च देवता इन्द्रो बीजं पराशक्तिः तारं कीलकमीरितं धर्मार्थकाममोक्षार्थ विनियोग इतीरितः अस्य श्रीवामदेवकवचस्य भैरवऋषिः अनुष्टुप् छन्दः श्रीवामदेवो देवता इन्द्रो बीजं पराशक्तिः तारं कीलक्रीं धर्मार्थकाममोक्षार्थे कवचपाठे विनियोगः भैरवऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीवामदेवदेवतायै नमः हृदि इन्द्रो बीजाय नमः गुह्ये पराशक्तये नमः पादयोः तारं कीलकाय नमः नाभौ कवचपाठे विनियोगः सर्वाङ्गे अथ ध्यानं वरक्षमालाभयढक्कहस्तः सरोजकिञ्जल्कसमानवर्णः त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीच्यां दिशि वामदेवः ॐ वां शिरः पातु मे देवो ललाटं ह्रीं सदा मम वामदेवः प्रदेशं मे बीजद्वयस्वरूपिणं हुं पातु लोचनद्वन्द्वं मुखं हि बीजरूपिणं ह्रीङ्कारो कण्ठदेलं ह्रीं पातु स्कन्धयोर्मम वामदेवो सदा पातु भुजौ सव्येतरौ मम ह्रीङ्कारो हृदयं पातु ह्रीं सेव्यादुदरं मम ह्रीं नाभौ पातु सततं देवो ह्रीङ्काररूपकः अव्यान्मे लिङ्गदेशञ्च ह्रीं रक्षेद्गुददेशके चन्द्रबीजं पातु पादौ नमः पादतलं मम दशाक्षरः पातु नित्यं सर्वाङ्गं मम सर्वदा अन्तर्बहिश्च मां पातु वामदेवश्च भैरवः भगलिङ्गामृतप्रीतो सर्वसन्धिषु रक्षतु शङ्करो मां सदा पातु ममेन्द्रियसमानकं शिवो ममेन्द्रियार्थेषु रक्षयेदखिलेष्वपि वामदेवः पश्चिमेव्या दक्षिणे देवदत्तकः भगलिङ्गामृतप्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वे सङ्घारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च घोररावाट्टाट्टहासो मे शिवो त्वं सुशोभितः पातु विघ्नेषु घोरेषु जगद्रुधिरभक्षकः करालवदनो घोरः प्रेतकोलाहलप्रियः मुक्तकेशः सुकेशश्च मदिरोन्मत्तभैरवः देवदत्तो महोग्रश्च सदा श्मशानगः परः शिरसः पादपर्यन्तं
देवदत्तोऽवतास्तदा इतीदं कवचं दिव्यं साधकानां सुदुर्लभं मन्त्रसिद्धिकरं साक्षान् महादेवस्य भासितम् इदं कवचमज्ञात्वा योजयेद्वामदेवकः शतलक्षप्रजप्तोऽपि तस्य देवो न सिद्ध्यते न शस्त्रघातमाप्नोति सोचिरन्मृत्युमापुनुयात् मन्त्रेण म्रियते योगी रक्षयेत् कवचं परं त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरणतुल्योऽसौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यस्तस्यवश्यं जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वमङ्गलं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यञ्च गोपनीयं स्वयोनिवत् श्रीभैरव उवाच अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकं मूलमन्त्रस्वरूपं च विश्वमङ्गलकाभिधं सर्वसम्पत्प्रदं चैव वामदेवस्य पार्वती गुह्यातिगुह्यं परमं मूलविद्यामयं ध्रुवं परमार्थप्रदं नित्यं भोगमोक्षैककारणं महाभयहरं देवी महैश्वर्यप्रदं शिवे कवचस्यास्य देवेशि ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं वामदेवश्च देवता इन्द्रो बीजं पराशक्तिः तारं कीलकमीरितं धर्मार्थकाममोक्षार्थ विनियोग इतीरितः अस्य श्रीवामदेवकवचस्य भैरवऋषिः अनुष्टुप् छन्दः श्रीवामदेवो देवता इन्द्रो बीजं पराशक्तिः तारं कीलक्रीं धर्मार्थकाममोक्षार्थे कवचपाठे विनियोगः भैरवऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीवामदेवदेवतायै नमः हृदि इन्द्रो बीजाय नमः गुह्ये पराशक्तये नमः पादयोः तारं कीलकाय नमः नाभौ कवचपाठे विनियोगः सर्वाङ्गे अथ ध्यानम् वरक्षमालाभयढक्कहस्तः सरोजकिञ्जल्कसमानवर्णः त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीच्यां दिशि वामदेवः ॐ वां शिरः पातु मे देवो ललाटं ह्रीं सदा मम वामदेवः प्रदेशं मे बीजद्वयस्वरूपिणं हुं पातु लोचनद्वन्द्वं मुखं हि बीजरूपिणं ह्रीङ्कारो कण्ठदेलं ह्रीं पातु स्कन्धयोर्मम वामदेवो सदा पातु भुजौ सव्येतरौ मम ह्रीङ्कारो हृदयं पातु ह्रीं सेव्यादुदरं मम ह्रीं नाभौ पातु सततं देवो ह्रीङ्काररूपकः अव्यान्मे लिङ्गदेशञ्च ह्रीं रक्षेद्गुददेशके चन्द्रबीजं पातु पादौ नमः पादतलं मम दशाक्षरः पातु नित्यं सर्वाङ्गं मम सर्वदा अन्तर्बहिश्च मां पातु वामदेवश्च भैरवः भगलिङ्गामृतप्रीतो सर्वसन्धिषु रक्षतु शङ्करो मां सदा पातु ममेन्द्रियसमानकं शिवो ममेन्द्रियार्थेषु रक्षयेदखिलेष्वपि वामदेवः पश्चिमेव्या दक्षिणे देवदत्तकः भगलिङ्गामृतप्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु
पूर्वे संहारभैरवः दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च घोररावाट्टाट्टहासो मे शिवो त्वं सुशोभितः पातु विघ्नेषु घोरेषु जगद्रुधिरभक्षकः करालवदनो घोरः प्रेतकोलाहलप्रियः मुक्तकेशः सुकेशश्च मदिरोन्मत्तभैरवः देवदत्तो महोग्रश्च सदा श्मशानगः परः शिरसः पादपर्यन्तं देवदत्तोऽवतास्तदा इतीदं कवचं दिव्यं साधकानां सुदुर्लभं मन्त्रसिद्धिकरं साक्षान् महादेवस्य भासितम् इदं कवचमज्ञात्वा योजयेद्वामदेवकः शतलक्षप्रजप्तोऽपि तस्य देवो न सिद्ध्यते न शस्त्रघातमाप्नोति सोचिरन्मृत्युमापुनुयात् मन्त्रेण म्रियते योगे रक्षयेत् कवचं परं त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयोष्टौ करे तस्य महेश इव चापरः रूपेण स्मरणतुल्योऽसौ कामिनीनां प्रियो भवेत् तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते यो ददाति सुशिष्येभ्यस्तस्य वश्यं जगद्भवेत् गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितं यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः श्रीविश्वमङ्गलं नाम कवचं न प्रकाशयेत् रहस्यातिरहस्यञ्च गोपनीयं स्वयोनिवत् श्रीरुद्रयामले तन्त्रे श्रीविश्वमङ्गलं नाम वामदेवकवचं सम्पूर्णं जय जय श्री शाम्ब सदाशिवार्पणमस्तु। इसी प्रकार के वीडियो देखने के लिए चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव।